हरैर्मः काव्य अर्थापत्यलङ्कारः काव्यार्थापत्यलङ्कारः कौमुत्येन इति वर्तते तन्न कैमुत्येन कौ इति न ओके तत् त्रिडितं दट इज नॉट गुड कैमुत्येन ओके कौन कै कैमुत्येन अर्थसंसिद्धिः काव्यार्थापत्तिः इष्यते सजितः तन्मुखेन इन्दुः कावार्ता सरसीरुहाम् इति ओके यत्र कैमुत्येन अर्थस्य सिद्धिः भवति तत्र काव्यार्थापत्तिः अलङ्कारः इति उच्यते कैमुत्येन इत्यस्य अर्थः कः किमुत किं वक्तव्यम् इति इदानीं भवत्याः समीपे 100 रूप्यकाणि सन्ति भवती एव उक्तवती मम समीपे 100 रूप्यकाणि सन्ति इति इदानीं पुनः किं वक्तव्यं वा मम समीपे 50 रूप्यकाणि सन्ति इति वक्तव्यं वा न वक्तव्यं 50 मीन्स 50 रुपीस् यदि भवत्याः समीपे 100 रूप्यकाणि सन्ति मम समीपे पद्मावत्याः समीपे 50 रुपीस् सन्ति इति वक्तव्यं वा ज्ञायते अर्थात् सिद्धिः भवति यदि 100 रूप्यकाणि सन्ति तर्हि 50 रूप्यकाणि भवत्याः समीपे वर्तन्ते इति अस्माकं ज्ञायते एव तदेव अर्थापत्तिः इति उच्यते तदेव उच्यते सजितः त्वन्मुखेन इन्दुः जितः सुंदरीं प्रति नायकः वदति हे सुंदरी त्वन्मुखेन अर्थात् तव मुखं किं कृतं तव मुखम् इन्दोः उपरि जयं सम्पादितम् इंदुः त्वन्मुखेन पराजितः कान्त्या अतः मया किं वक्तव्यं वा कमलस्य कमलमपि जेष्यति इति वक्तव्यं वा साक्षात् इंदुः एव त्वन्मुखेन जितः अतः का वार्ता सरसीरुहां नाम कमलानां वार्ता का किं वक्तव्यं वा कमलमपि त्वन्मुखेन जितम् इति वक्तव्यं वा कमलादपि अत्यन्तं सुन्दरो वर्तते चन्द्रः सः चन्द्रः एव त्वन्मुखेन जितः वर्तते चेत् अन्येषां का कथा अन्येषां कृते किं वक्तव्यं वा इति उच्यते अत्र अतः अत्र कः अलङ्कारः अर्थापत्ति अलङ्कारः काव्यार्थापत्तिः अलङ्कारः इति अर्थापत्तिः इति किञ्चित् प्रमाणम् इति उच्यते भाट्टनये अद्वैतनयेपि प्रत्यक्षम् अनुमानं शब्दः उपमानम् अर्थापत्तिः इति प्रमाणम् इति उच्यते परन्तु काव्ये तत् स्वीकृत्य यदि उच्यते तर्हि काव्यार्थापत्तिः अलङ्कारः इति अत्र उक्तम् अतः यतः तत्र किमुच्यते कश्चन देवदत्तः वर्तते देवदत्तः कथमस्ति पीनः अयं देवदत्तः परन्तु दिवा न भुङ्क्ते मध्याह्नकाले किञ्चिदपि न स्वीकरोति जलमपि न स्वीकरोति अन्नमपि न स्वीकरोति किमपि न स्वीकरोति परन्तु अयं देवदत्तः कथमस्ति पीनः अनेन किं सिद्ध्यति पीनो देवदत्तः दिवा न भुङ्क्ते एवं चेत् रात्रौ सम्यक् भुङ्क्ते इत्यर्थः दिवा यद् भोक्तव्यमासीत् तदपि आहत्य रात्रौ एव एकदा एव सर्वं भुङ्क्ते इत्यर्थः एवञ्च पीनो देवदत्तः दिवा न भुङ्क्ते पीनः पीनत्वं वर्तते चेत्
ओ देवदत्तः रात्रिभोजनवान् इति वक्तव्यं वा न वक्तव्यं ज्ञायते तदेव अर्थापत्तिः ज्ञातं वा तदेव उक्तं मया भवत्याः समीपे एकसहस्रं मया उक्तं पद्मावती कियद्वर्तते तव समीपे 1000 रूप्यकाणि सन्ति पुनः अहं किं प्रश्नं करोमि वा पद्मावती तव समीपे 100 रूप्यकाणि सन्ति वा इति कः यः कोऽपि प्रश्नं करोति वा नैव करोति कुतः यदि 1000 रूप्यकाणि सन्ति इति यदि वदति तर्हि तत्समीपे 100 रूप्यकाणि अवश्यं भविष्यत्येव अतः भवन्त्येव अतः किमुत तद्वक्तव्यं वा इति अर्थः अतः कैमुत्येन किमुत इति कथनेनैव अर्थसंसिद्धिः अस्माकं यत्र भवति तत्र काव्यार्थापत्तिः अलङ्कारः तदेव उच्यते कैमुत्येन कैमुतिक एतदेव कैमुतिकन्यायम् इति उच्यते संस्कृतभाषायां कैमुतिकन्यायेन अर्थात् बली कश्चित् आसीत् महाबलवान् कश्चित् आसीत् सः किं कृतवान् सः अत्यन्तं राज्ये अत्यन्तं बलिष्ठः यः आसीत् युद्धे तमेव पराजितवान् ज्ञातं वा चैत्रः बलि चैत्रः किं कृतवान् राज्यान्तरं प्रति गतवान् अन्यत् राज्यं गतवान् तत्र कः बलिष्ठः प्रख्यातः बलिष्ठः अत्यन्तं बलिष्ठः तस्मिन् राज्ये कः मैत्रः मैत्रं जितवान् एवं चेत् तद्राज्ये अन्ये वर्तन्ते ये बलिनः तेषां जयः अस्य भवति वा न वा भवत्येव तद् वक्तव्यं वा न वक्तव्यं तदेव उच्यते कैमुतिकन्यायम् इति उच्यते अर्थसंसिद्धिः विवक्षितार्थसिद्धिः काव्यार्थापत्तिः यत्र तदेव उच्यते दण्डापूपिका इति भवेत् तत्र दण्डापूदी इति किमपि लिखितं दण्डापूपिकादि न्यायेन अर्थसिद्धिः वर्ण्यते तत्र काव्यार्थापत्तिः इति निष्कर्षः शास्त्रेपि अर्थापत्तेः सत्त्वात् तद्वारणाय काव्यपदम् इति केचित् तदेव मया पूर्वमेव उक्तं भाट्टनये अद्वैतनयेपि अर्थापत्तिः प्रमाणमिति उच्यते सादृश अर्थापत्तिः अत्र न उपवर्ण्यते अस्माभिः किन्तु काव्ये किमुता इति कथनेन यत्र अस्माकम् अन्यपदार्थस्य सिद्धिर्भवति तत्र अर्थापत्तिः इति अलङ्कारः भवति इति वक्तुम् अस्माभिः काव्य अर्थापत्तिः अलङ्कारः इति अङ्गीकृतं न पुनः अर्थापत्तिः अलङ्कारः इति उक्तः अस्माभिः कुतः अर्थापत्तिः प्रमाणम् इति अन्यैः स्वीकृतं वर्तते अतः वस्तुतस्तु अर्थापत्ति प्रमाणात् विलक्षणैव काव्यार्थापत्तिः तत्र अत्र च किञ्चित् साम्यं वर्तते पूर्णरूपेण साम्यं नास्ति इति अत्र उच्यते यः सुन्दरत्वेन आह्लादकारित्वेन च प्रसिद्धः अथवा पद्मजेता इन्दुः तौ मुखेन जितः एवं सति सरसीरुहां पद्मानां का वार्ता का कथा इति अत्र उदाहरणं दत्तम् अत्र येन पद्मजेता इन्दुः अर्थात् पद्मं जितवान् यः इन्दुः वर्तते सः पद्मजेता इन्दुः जितः तेन पद्मानि जितानि इति किं वक्तव्यं यतः पद्मजेता कः वर्तते इन्दुः चन्द्रः पद्मं जितवान् वर्तते कान्त्या तादृश इन्दुं कः जितवान् तव मुखम् इन्दुमपि जितवान् तव मुखम् इन्दुमपि जितवत् मुखम् इति नपुंसकलिङ्गः अतः जितवान् इति न भवति जितवत् तव मुखम् इन्दुमपि जितवत् एवं चेत् पद्मं
तौ मुखं जितवत् इति किं वक्तव्यं वा इति न वक्तव्यम् इति दण्डापूपिकान्यायेन पद्मजयरूपस्य अर्थस्य संसिद्धेः अर्थापत्तिः अतः दण्डापूपिकान्यायम् इति अत्रापि उच्यते अर्थापत्तिः इति अन्यत्र वक्तुं दण्डापूपिकन्यायः अथवा कैमुतिकन्यायः बोथ आर सेम हि दण्डापूपिकन्याय इत्यस्य अर्थः कः दण्ड अपूपिकन्याय इति इंग्लिश मध्ये तल्लिखितं तत् पश्यतु where the desired idea is obtained by the application of Kaimutikanyaya, the figure of speech is called as Kavyarthapatti Alankara. When a difficult thing is said to have been done, it goes without saying that minor things would have been done, and this is called Kaimutikanyaya or Danda Apupikanyaya. Okay? What is Danda Apupikanyaya means when a rat is said to have gone away with the stick to which the packet of cake was attached. Okay? It goes without saying that the cakes too are lost. Got it? Yes. That very moon has been vanquished by your face. Where is the question of lotuses? No, this is the example. Here the moon at whose rise the lotuses fade away, and therefore who is the conqueror of lotuses is said to have been vanquished by the lady's face. So the victory over the lotuses follows without specific mention. Got it? इदानीं काव्यार्थापत्तेः अपरम् उदाहरणं वर्तते अधरोऽयम् अधीराक्ष्याः बन्धुजीवप्रभाहरः अन्यजीवप्रभां हन्तः हरतीति किमद्भुतम् बन्धुजीवः बन्दूकपुष्पं बन्दूकपुष्पम् इति वर्तते ओके इट इज अ टाइप ऑफ फ्लावर बन्दूकपुष्पम् तत्प्रभाहरः बन्दूकपुष्पम् अधरः अयम् अधीराक्ष्याः बन्धुजीवप्रभाहरः इति वर्तते कस्याश्चित् नायिकायाः अधरः यः वर्तते सः अधरः अत्यन्तं रक्तवर्णयुक्तः वर्तते ज्ञातं वा बन्दूकपुष्पं कथं भवति अत्यन्त रक्तवर्णयुक्तं भवति बन्दूकपुष्पम् एवञ्च नायिकां प्रति अत्र नायकः वदति तव अधरः अधीराक्ष्याः नाम किम् अधीराक्ष्याः इत्यस्य सुन्दराक्ष्याः अधीराणि अक्षिणी अधीराणि अक्षिणी यस्याः सा अधीराक्षी तस्याः अधीराक्ष्याः षष्ठी विभक्ति एकवचनम् सुन्दराक्षी इत्यस्य सुन्दराक्ष्याः इत्यर्थः अधीराक्ष्याः अयम् अधरः बन्धुजीवप्रभाहरः
अर्थात बंदूक पुष्पम वर्तते तत्प्रभाम एव हरति। बंदूक पुष्पम यद्यपि अत्यंतं रक्तवर्णं युक्तं सुंदरं वर्तते, तस्य बंदूक पुष्पस्य या प्रभा वर्तते, या कांतिर्वर्तते, तां कांतिम एव तव अदरः हरति। एवञ्चेत् अन्यजीव प्रभां हंत हरति इति किमद्भुतम्? अन्यजीव अन्येषां मनुष्याणां प्रभां कांतिं हरति इति किं वक्तव्यं, किमद्भुतम्? परन्तु अत्र सूक्ष्मरूपेण किञ्चित् स्वारस्यं वर्तते। अत्र पश्यतु, बन्धुजीवप्रभाहरः इति वर्तते। हे सुंदरी, तव अयम् अधरः किं करोति? बन्धुजीवानां प्रभां हरति इति उक्तम्। तव बान्धवाः ये वर्तन्ते, बान्धवाः एव ये वर्तन्ते, तेषां जीवानां प्रभाम् एव हरति इति श्लेषार्थः। एवञ्च बान्धवानां मनुष्याणां जीवानां प्रभां तव अदरः हरति। एवञ्चेत् ये न बान्धवाः तेषां मनुष्याणां प्रभां हरति इति किं वक्तव्यं वा इति स्वारस्यम्। श्लेषः यतः बन्धुजीव इत्यस्य अर्थद्वयम्। बान्धव मनुष्याः इति एकः अर्थः, अपरः अर्थः कः? बन्दूकपुष्पम् इति अपरः अर्थः। एवञ्च बन्धूनां जीवानां प्रभाहरश्च इति क्लेशमूल अभेद अध्यवसानेन बन्धुजीवप्रभाहरस्य अन्यजीवप्रभाहरत्वम् अनुक्तसिद्धम् कथनेनैव अस्माकं तत्सिद्धं भवति इति काव्यार्थापत्तिः अलङ्कारः। अभूद्वा? समीचीनम्। एतत् काव्यलिङ्गालङ्कारः। समर्थनीयस्य अर्थस्य काव्यलिङ्गं समर्थनम्। Where an expressed idea which is in need of justification, so it is substantiated by another idea, so it is Kavilinga Alankara. Samarthani arthasya Kavyalingam samarthanam iti vartate. समर्थनीयस्य अर्थस्य काव्यलिंगं समर्थनम्। समर्थनीयः अर्थः कः? तादृश अर्थस्य यदि समर्थनं क्रियते तर्हि काव्यलिङ्गालङ्कारः इति उच्यते। जितोऽसि मन्दकन्दर्पः मच्चित्तेऽस्ति त्रिलोचनः। अत्यन्तं समीचीनं वर्तते। कन्दर्पं प्रति, मन्मथं प्रति कश्चन वदति, मन्मथ, अहं त्वां जितवान्। ज्ञातं वा पद्मावती? मन्मथं कश्चन वदति, न लब्धं वा? पूर्णतया न ज्ञातं। न ज्ञातं वा? समर्थनीयस्य अर्थस्य काव्यलिङ्गं समर्थनं। कश्चन अर्थः वर्तते, तादृश अर्थस्य समर्थनीयम् अन्यदर्थम् अपेक्षितं वर्तते। समर्थनेन विना तत् सिद्धं न भवति। एवञ्च समर्थनीयः यः अर्थः भवति, अर्थात् तदेव उच्यते। इदानीं पश्यतु, उदाहरणं पश्यतु। जितोऽसि मन्दकन्दर्प मच्चित्तेऽस्ति त्रिलोचनः। इदानीं कन्दर्पं प्रति, कन्दर्पः कः? कन्दर्पो दर्पको
ಅಂತಿರೋದು. ಅನಂಗಃ ಕಂದರ್ಪಃ ಮನ್ಮಥಃ. ಮನ್ಮಥಂ ಪ್ರತಿ ಕಶ್ಚನ ಪುರುಷಃ ವದತಿ, ಹೇ ಮನ್ಮಥ ಅಹಂ ತ್ವಾಂ ಜಿತವಾನ್ ಇದೇ ಉಕ್ತವಾನ್. ಹೇ ಮಂದ ಕಂದರ್ಪ ಜಿತೋಸಿ ಮಯಾ ಭವಾನ್ ಇದಾನಿಂ ಜಿತೋಸಿ ಅರ್ಥಾತ್ ಅಹಂ ತ್ವಾಂ ಜಿತವಾನ್. ಹೇ ಕಥಂ ಮನ್ಮಥಂ ಜೇತುಂ ಶಕ್ಯತೆ? ಸರ್ವತ್ರ ಮನ್ಮಥಃ ಏವ ಜಯತಿ ಕಿಲ ಸರ್ವಾನ್ ಪ್ರತಿ ಸರ್ವೇಷಾಂ ಉಪರಿ ಇತಿ ಚೇತ್ ಹೇ ನೈವ ಕುತಃ ಇತಿ ಚೇತ್ ಮಚ್ಚಿಸ್ತೆ ಸ್ತಿ ತ್ರಿಲೋಚನಃ. ಮಚ್ಚಿತ್ತೆ ಮಮ ಮನಸಿ ಸಾಕ್ಷಾತ್ ಶಂಭುಃ ವರ್ತತೆ, ಶಿವಃ ಅಸ್ತಿ इति उक्तम्. एवञ्च मन्मथस्य अत्र जयः उक्तः, परन्तु यः कोऽपि मन्मथं जेतुं न शक्नोति. अतः मन्मथस्य जयः कथं प्राप्तः इति अयमर्थः समर्थनीयो भवति. वितौट् गिविंग ए प्रॉपर रीजन न one cannot agree this type of meaning. Okay, तदेव उच्यते. मन्मथं तन् प्रति उक्तवान्, हे मन्मथ, हे मंद मन्मथ, त्वाम् अहं जितवान्. How can it possible, man? Nobody can win, nobody can occupy me. Okay, तदानीं सः वदति, हे मच्चित्ते अस्ति त्रिलोचनः, मम मनसि साक्षात् शिवः वर्तते, अतः अहं त्वां जितवान्. यतः शिवः किं कृतवान्? मन्मथं भस्मीकृतवान्, दग्धवान्. मन्मथं दग्धवान् कः? शिवः. तादृश मन्मथनाशकः यः शिवः वर्तते, सः एव मम मनसि यदि भवति तर्हि सुलभरूपेण अहं त्वां जितवान् इति उक्तम्. एवञ्च मन्मथजयः इति कश्चन अर्थः. मन्मथजयः इति कश्चन अर्थः अयं समर्थनीयः अर्थः. तस्य समर्थनम् आवश्यकं भवति. अन्यथा only if we give only the statement, hey, I won on you, so it is not completed. How can you win the Manmatha? Then some reason has to be tell there. Okay, it has to be told. Okay, that's why where an expressed idea which is in need of justification, so it is substantiated by another idea, it is Kavyalinga Alankara. Samarthaniyasya arthasya Kavyalingam samarthanam. Yaha arthaha samarthaniyo bhavati tadrisha arthasya यत्र समर्थनमपि कृतं वर्तते तत्र काव्यलिङ्गालङ्कारः. अत्र मन्मथस्य जयः इति अर्थः अयं समर्थनीयो भवति. तत् अत्र मच्चित्ते अस्ति त्रिलोचनः इति अन्येन वाक्येन समर्थनमपि अन्येन वाक्येन अत्र कृतम् अस्ति. अतः अत्र काव्यलिङ्गालङ्कारः इति उच्यते. तदेव उक्तम्. समर्थनीयस्य समर्थन अपेक्षितस्य अर्थस्य समर्थनं काव्यलिङ्गं नाम अलङ्कार. हे मंद मूढ कंदर्प त्वं जितोसि मम चित्ते त्रिलोचनः अस्ति इति उदाहरणम्. अत्र मदनजयस्य दुष्करत्वात् तज्जय उपन्यासः समर्थनम् अपेक्षते. स्वान्तःकरणे मदनदाहक त्रिलोचन सन्निधान प्रदर्शनेन तत्समर्थनं कृतम् इति अत्र काव्यलिङ्गालङ्कारः. समर्थकः हेतुः वाक्यार्थः भवति, क्वचित् अत्र वाक्यार्थः भवति. मच्चित्ते अस्ति त्रिलोचनः, मम मनसि त्रिलोचनः वर्तते इति वाक्यार्थः एव अत्र समर्थकः भवति. क्वचित् प्रदेशे एकमेव पदं भवति तत्र, अतः तदेव उच्यते वाक्यार्थः भवति, पदार्थः भवति. मच्चित्ते अस्ति त्रिलोचनः इति वाक्यार्थः अत्र हेतुत्वेन उपन्यस्तः. अतः अत्र वाक्यार्थकाव्यालिङ्गालङ्कारः. काव्यलिङ्गस्य अपरं तदेव उक्तं.
There, fool Cupid, you are vanquished. Vanquished. There is the three-eyed Lord in my minds, is the example. Here, the conquest of Cupid is an improbable idea which needs justification, and it is established by the reason that Shiva is present in the mind. So, Shiva is the destroyer of Cupid. The reason establishing the idea may be expressed in a sentence or by a word. So, here it is in a sentence. Machitte sthit trilochanaha. So, वाक्यार्थ रूप काव्यलिंगालंकारः यदि पदेन समर्थ्यते तर्हि पदार्थ काव्यलिंगालंकारः इति भवति. अत्र भेदः नैव प्रदर्शितः. भस्मोद्धूलन भद्रमस्तु भवते रुद्रक्षमाले शुभे आसोपान परंपरे गिरिसुता कांतालयालंकृते अद्याराधन तोषितेन विभुना युष्मत्सपर्या सुखालोकोच्छेदने मोक्षनामनि महा मोहे निलीयामहे इति अस्यैव काव्यलिङ्गालङ्कारस्य अपरम् उदाहरणम् अत्र लिखितं वर्तते. मोक्षः वर्तते. मोक्षस्य महामोहनत्वं यदि उपवर्ण्यते तदप्रसिद्धं भवति. महामोहनत्वं मोहत्वं महामोहत्वं मोक्षं प्रति यः कोऽपि वदति वा? नैव वदति. एवञ्च यदि मोक्षः यः अर्थः वर्तते तत् महामोहकः भवति इति यदि वाक्यं प्रयुङ्क्ते तर्हि तस्य समर्थनम् आवश्यकं भवति. कथं महामोहकत्वं मोक्षस्य वदतु इति you have to tell a reason how it will become महामोहक. एवञ्च महामोहत्वम् अप्रसिद्धं समर्थनम् अपेक्षते. तच्च युष्मत् सपर्या सुखालोकोच्छेदिनी इति पदार्थेन समर्थितम् इति अत्र पदार्थहेतुकं काव्यलिङ्गालङ्कारः. ज्ञातं वा पूर्णरूपेण? अपरम् उदाहरणं पूर्णरूपेण न ज्ञातम्. भस्मोद्धूलन भद्रमस्तु इदानीं शिवं प्रति वदति. हे भस्मोद्धूलन, भस्मेन अभिषिक्तः वर्तते शिवः, अतः हे भस्मोद्धूलन, भस्मम् इति वर्तते किल. भस्मसु सः सर्वदा तत्रैव वसति किल, स्वाङ्गानि लेपयति. अतः भस्मोद्धूलन भवते भद्रम् अस्तु, तव मङ्गलमस्तु इति वदति. हे रुद्राक्षमाले शुभे, शुभे रुद्राक्षमाले भवते भद्रम् अस्तु. कंठे किं वर्तते? रुद्राक्षमाला. हे रुद्राक्षमाले इति संबोधनं. पुनः रुद्राक्षमाला माले मालाः. हे माले रुद्राक्षमाले भद्रम् अस्तु. हा सोपान परंपरे गिरिसुता कांतालयालंकृते. गिरिसुता कांता, गिरिसुता नाम पार्वती. पार्वत्याः कांता कः? कान्तः कः? शिवः. तस्य आलयः कः? हिमालयः. गिरिसुता कांतालय अलंकृते सोपान परंपरे. परंपरा परंपरे परंपराः. हे परंपरे सोपान परंपरे. हा
अद्याराधनत तोषितेन विभुना युष्मत् सपर्या सुखालोकोच्छेदिनी मोक्षनामिनी महामोहे निलीयामहे अद्य आराधना तोषितेन विभुना युष्मत् सपर्या सुखालोकाच्छेदिनी लोकोच्छेदिनी तदेव उच्यते युष्मत् सपर्या सपर्या नाम किं पूजा पूजा इत्यस्य सत्कारः पूजा इत्यस्य सपर्या इत्युच्यते युष्मत् सपर्या सुख आलोक सुखालोकोच्छेदिनी तदेव उच्यते युष्मत् सपर्या सुखालोकोच्छेदिनी मोक्षनामनी यदि मोक्षः भवति तर्हि हिमालयं प्रति आगत्य तत्र कैलासशिखरम् इति यद्वर्तते तत्र भवान् भस्मोद्धृताङ्गः भवान् तत्रैव तिष्ठति तव सपर्यां कर्तुम् अस्माकं शक्यते पूजां कर्तुं शक्यते तेन अस्माकम् अतीव आनन्दः भवति यदि अस्माकं यदि मोक्षः उपलभ्यते तर्हि प्रतिदिनम् अत्र कैलासशिखरं प्रति आगत्य तव पूजा इत्यादिकं यदस्माभिः क्रियते प्रतिदिनं तेन यत् सुखम् अस्माभिः उपलभ्यते तत् सुखं विनष्टं भवति कुतः मोक्षस्य प्राप्तत्वात् अतः मोक्षमेव मास्तु इति अतः मोक्षनामिनि महामोहे मोक्षः इति मोक्ष इति यद्वर्तते तत् महामोहः तत्र किमपि न भवति मोक्षादपि अत्रैव यदि भवामः वयं तर्हि अत्र तव पूजाकरणेन अस्माकं मनसि महान् आनन्दः समुदेति अतः मोक्षः इति यद्वर्तते तादृश नामनि महामोहः इति इति मोक्षस्यैव महामोहत्वम् उक्तम् एवञ्च तस्य समर्थनं कथं करणीयं मोक्षस्य महामोहत्वं कथम् इति चेत् महामोहत्वं कुतः इति चेत् यदि मोक्षः उपलभ्यते तर्हि तव पूजां कर्तुं न शक्यते अतः तदर्थं मोक्षः अपि मास्तु तन्महामोहः अस्माकं यदि तन्न भवति सर्वदा अहं कैलासशिखरं प्रति गत्वा शिवस्य पूजां सपर्यां विधाय तदेव उच्यते अद्याराधनतोषितेन विभुना युष्मत् सपर्या सुखालोकोच्छेदिनी तव पूजाकरणेन यत् सुखं तद् सपर्या सुखं तादृश लोकोच्छेदिनी एतादृश लोकः अस्माकं न उपलभ्यते मोक्षः अन्यत्र वर्तते तत्र गन्तव्यं भवति एवञ्च तव पूजा सुखम् अस्माकं न भवति अतः मोक्षः एव महामोहः इति अत्र कविना उक्तं तस्य समर्थनम् एतदर्थम् इति अत्र काव्यार्थापत्तिरलङ्कारः हरे नमः धन्यवादः आचार्य स्टाप करो रेकॉर्ड